क्वासं त्वत्र स्वरसतः स्वारस्य अतिलङ्घनम् अत्र नास्ति। स्वारस्य तव्य इति प्रत्यये अतिलङ्घनं नास्ति, यतो तत्र कश्चित् कारणमपि नास्ति। द्वितीया विभक्ति स्वारस्यात् उल्लङ्घनवद् इति चात् इति स्याद् इति चेत् न प्रयाजशेषेण हविष्यविधारयति इत्यादिवत् इत्यत्र प्रयाजशेष प्रातिपादिकानुसारेण तृतीया विभक्ति अवगत गुणभावस्यैव वेदाङ्गानि इति स्मृतौ अङ्गप्रातिपदिकानुसारेण द्वितीया विभक्ति अवगत प्राधानस्य त्यागे अभि स्वाध्याय विधिवाक्यगत तव्य प्रत्यय स्वारस्य त्यागे कारणाभावात्। अत्र कारणाभावे स्मृत्यादौ यत् द्वितीया विभक्ति प्राप्त प्राधान्यस्य त्यागे कश्चित् कारणं नास्ति, तद्वत् इहापि कश्चित् स्वारस्य त्यागस्य कारणं नास्ति। कारणाभावात् नित्यस्य अध्ययनस्य अर्थज्ञानपर्यन्तत्वेपि पर्यन्तत्वे नित्यकर्तव्योपयोगी ब्रह्मविचारस्यापि विरक्त अविरक्त साधारणेन स्वैरपि कर्तव्यतापत्या परीक्ष्य लोकान् इत्यादि श्रुति विरोधापत्तेश्च। अत्र यथा अस्माकं मते भवति शाङ्करमते क्षमादिषु सत्सु धर्म जिज्ञासायाः पूर्वं पश्चाच्च ब्रह्म जिज्ञासितुं शक्यः। तो विरक्तेन अत्र विरक्तेन साक्षात् ब्रह्म जिज्ञासायां प्रवर्तितुं शक्यते अस्माकं पक्षे। अविरक्तेन आदौ यः स्वर्गादिषु यस्य महत्त्वबुद्धिः वर्तते कर्मज्ञानेन धर्मविचारेण धर्मज्ञानेन तस्य तत्तत् फलेषु यदानीं तस्य निर्वेदः भवति तदनन्तरं तस्य ब्रह्मज्ञाने अधिकारः। तदत्र अनेन को वर्तते तथा विरक्त साधारणेन सर्वैरपि कर्तव्यतापत्या परीक्ष्य लोकान् इत्यादि श्रुति विरोधापत्तेश्च। कर्मचितान् ब्राह्मणो निर्वेदमाया नास्त्य कृतः कृतेन, ये श्रुति वर्तते। परीक्ष्य लोकान् क्वासिताच्च अत्र आगतः स्वाध्याय विधिवाक्यगत तव्य प्रत्यय स्वारस्य त्यागे कारणाभावात् नित्य स्वाध्यायस्य अर्धज्ञानपर्यन्तत्वे नियत कर्तव्य अग्निहोत्रादनुष्ठानोपयोगी कर्मभाग ज्ञानार्थस्य धर्मविचारस्य इव यथा नित्य अग्निहोत्र इत्यादि अनुष्ठानोपयोगी कर्मभागस्य ज्ञानं तस्य पूर्वमेव भवति। यावत् आसमं तात् कृत्स्न वेदस्य अर्थज्ञानं भवति कृत्स्नस्य, तस्य पूर्वमपि नित्यानुष्ठेय संध्यावन्दन अग्निहोत्रादि अनुष्ठेयानां उपयोगी ज्ञानं तस्य पूर्वमपि भवति। तद्वत् यथा तत्र धर्मविचारस्य पूर्वमेव एतेषां ज्ञानं भवति भवितव्यं वा, तद्वत् ब्रह्मविचारस्यापि विरक्तसाधारण्येन सर्वैरपि कर्तव्यतापत्या ब्रह्मविचारः सर्वेभ्यः करणीयं। कर्तव्यताम् आपतति सर्वेभ्यः, विरक्तः वा स्यात् अविरक्तः वा स्यात् सर्वेभ्यः ब्रह्मविचारः करणीयम्। ये सरस्वत्याः मंत्रे पठन्ति शुक्लां ब्रह्मविचारसारपरमाम् जगद्व्यापिनी विरक्त साधारण्येन विरक्तेन अपि ब्रह्मविचारः करणीयम् अविरक्तेन अपि करणीयं सर्वैरपि कर्तव्यतापत्या लोकान् इत्यादि श्रुतिविरोधापत्तेश्च।
तत्र परीक्षलोकान् कर्मचितान् ब्राह्मणो निर्वेदमायात् नास्ति कृतः कृतेन। अत्र आयात् इत्यत्रापि विधि वर्तते। न चाध्ययन संस्कृतस्य वेदस्य लिंगात् अर्थज्ञाने विनियोगे अपि एष दोषः। तो तत् सर्वेभ्यः एतावता तु ज्ञातव्यम् एव। वेदाध्ययनं तदनन्तरम् अर्थज्ञानं तदनन्तरं तात्पर्यज्ञानं, तात्पर्यज्ञानस्य यावत् महातात्पर्यं निश्चीयते तावदपि इति मात्रं तु ज्ञातव्यम्। तो सर्वैरेव ब्रह्मविचारस्य कर्तव्यतापत्या परीक्षलोकानिति श्रुतिविरोधापत्तेश्च नो चेत् परीक्षलोकान् कर्मचितान् ब्राह्मणो निर्वेदमायात् इत्यत्र अस्मिन् श्रुतिविरोधः आपतति। न चाध्ययन संस्कृतस्य वेदस्य लिंगात् अर्थज्ञाने विनियोगे अपि एष दोषः। अध्ययन संस्कृतस्य वेदस्य लिंगात् लक्षण तत्र यत् लक्षणं यत् प्रोक्तं तस्य अर्थज्ञाने विनियोगेपि एषः दोषः अस्य दोषः न आयाति। यथा आधानविधिः अग्निसंस्कारमात्र पर्यवसायी इति आधानेन अर्जितस्य अग्नेर्यदा यदग्निसाध्यं कर्म नित्यं काम्यं वा कर्तव्यतया उपस्थितं तदा तत्र विनियोगः। आधानविधिः किं वसन्ते ब्राह्मणः अग्निन् आदधीत तत्तु आधान संस्कार मात्र पर्यवसायी आधान भवति। आहितायां वर्णौ यत् तेन अग्निसाध्यं यत् कर्म भवति नित्य काम्यं नैमित्तिकं तत् कर्तव्यतया उपस्थितं तदा तत्र विनियोगः। आधान विधि अत्र संस्कार मात्रे कश्चित् विनियोगः नास्ति। यथा वा धनार्जन विधिरर्थ प्राप्ति पर्यवसायी। धनार्जन विधि अर्थ प्राप्ति पर्यवसायी भवति। प्रतिग्रह धनार्जन विधि अपि भवति। बहु अन्नं ये किं वर्तते तैत्तिरीये आचार्याय नहीं बह्वन्नं प्राप्नुयात् यया अस्य पूर्वार्धः किं वर्तते अस्य मन्त्रस्य यया गया च विधया बह्वन्नं प्राप्नुयात् धनार्जन विधि अपि वर्तते। श्रीचरणा तत्र विधिया शब्दोऽपि वर्तते। न तु विधि न तस्मात् यया गया च विधया धनार्जन विधि विधया बहुवन्नं प्राप्नुयात्। धनार्जन विधि अर्थ प्राप्ति पर्यवसायी। तत्र प्रतिग्रहादिना अर्जितस्य धनस्य यदा यद् धनसाध्यं लौकिकं वैदिकं वा कर्म कर्तव्यतया उपस्थितं तदा तत्र विनियोगः। केवलं धनार्जनम् एव तावत् विनियोगः मुख्यं नास्ति। धनस्य लौकिके वैदिकेषु कर्मसु यत् भवति तत्र विनियोगः। ननु अध्ययनविधेरक्षरग्रहणमात्र पर्यवसायित्वेन अर्थज्ञानपर्यन्तत्वाभावेपि अधीत्य स्नायादिति विधेरपि अक्षरग्रहणानन्तरम् एव स्नानकर्तव्यता विधायितया स्नानात् पूर्वं कर्म विचारो न स्यात्। अत्र ननु इति कश्चित् मीमांसकः अत्र प्रत्यवस्थितः स तु कथयति कि अध्ययनविधेरक्षरग्रहणमात्र पर्यवसायित्वम् स्वाध्यायोऽध्येतव्यः इत्यत्र तव्यः केवलम् अक्षरग्रहणमात्र पर्यवसायी। तो अत्र अर्थज्ञानपर्यन्तत्वाभावे प्रमाणम् अधीत्य स्नायादिति ये विधिः अधीत्य स्नायात्। विधेरप्यक्षरग्रहणानन्तरम् एव स्नानकर्तव्यता विधायितया स्नानात् पूर्वं कर्म विचारो न स्यात्। न च स्नानान्तरम् एव दारपरिग्रहं कृत्वा अग्नीन् आधाय अवश्य कर्तव्यानाम्
अग्निहोत्रादिकर्मणामनुष्ठान सिद्ध्यर्थम अर्थज्ञानस्य अपेक्षितत्वात् तदर्थम सततः पूर्वं स्यादिति वाच्यम्। अतः तदर्थम सततः पूर्वं स्यादिति न वाच्यम्। नैव वादी कथयति अधीत्य स्नायात् तत्र स्नान केषां स्नानादि किं भवति तस्य स्नानस्य केषान्त तदनन्तरं भवति केशान्तस्नानमुद्वाहाग्निपरिकृतः वर्तते। केशान्त स्नानानन्तरं स्नानात् पूर्वमेव अर्थज्ञानम् अपि स्यात्। विधेरपि अक्षरग्रहणानन्तरम् एव स्नानकर्तव्यता विधायितया स्नानात् पूर्वो कर्मविचारो न स्यात्। न च स्नानान्तरमेव दारपरिग्रहं वेति चेत् स्नानान्तरं स्नात्वा दारपरिग्रहं तत्क्षणात् भवति, नो चेत् ते अनाश्रमिणः भवन्ति। स्नानानन्तरमेव दारपरिग्रहं कृत्वा अग्निनाथाय तो दारपरिग्रहानन्तरम् एव भवति अग्न्याधानम्। अग्नीन् आधाय अवश्यकर्तव्यानाम् अग्निहोत्रादिकर्मणाम् अनुष्ठानसिद्ध्यर्थम् अर्थगानस्य अपेक्षितत्वात् तदर्थं स ततः पूर्वं स्यात् इति असौ उत्तरपक्षः। स्नानात् पूर्वमेव अर्थज्ञानं स्यात्। कथं? तत्र स्नानानन्तरं दारपरिग्रह अग्न्याधानम् और अवश्य कर्तव्य अग्निहोत्र इत्यादि कर्मणाम् अनुष्ठानम् अर्थज्ञानं विना न भविष्यति। अतएव ततः पूर्वमेव अर्थज्ञानं स्यात्। तन्न इति अस्य खण्डनं क्रियते। तथा स इत्यधीत्य स्नायादिति श्रौतकर्म विरोध प्रसंगात्। तथा सति अधीत्य स्नायात् श्रौतकर्म विरोध प्रसंगात् तेन अधीत्य स्नायादिति श्रौतकर्म विरोधः आयाति। अग्निहोत्रानुष्ठानादि अपेक्षित ज्ञानस्य अध्ययन तदंगानुष्ठानादि अपेक्षित ज्ञानस्य एव उपदृष्टवचनात् वचनादिभिरपि संभवात्। अग्निहोत्रानुष्ठानादीनां कृते यद् ज्ञानम् अपेक्षते तत् संध्यावन्दनादि स्नानात् वेदस्नानात् तस्य पूर्वं व्रतस्नानं किं भवति? अस्य किं नाम? तस्य पूर्वमपि शक्यते। यथा नित्य संध्यावन्दन अग्निहोत्रादीनाम् अर्थज्ञानं भवति, तो स्नानात् पूर्वमेव तत् ज्ञानं शक्नोति। तथा च स्नायादिति श्रौत विरोध प्रसंगात् अग्निहोत्रादि अनुष्ठानापेक्षित ज्ञानस्य अध्ययनतदंगानुष्ठानादि अपेक्षित ज्ञानस्य उपदृष्टि वचनादिभिरपि संभवात्। च वाच्यम् अध्ययन संस्कृतस्य स्वाध्यायस्य विनियोगाकांक्षायां लिंगात् अर्थज्ञाने विनियोगो वेदेनैव वेदार्थो ज्ञातव्यः उपाय नियम पर्यवसायी। अत्र वेदेनैव वेदार्थो ज्ञातव्यः। ये कश्चित् ये श्रौतं योगेन योगः ज्ञातव्य इत्यादि वेदेनैव वेदार्थो ज्ञातव्यः। वाच्यम् अध्ययन संस्कृतस्य स्वाध्यायस्य विनियोगाकांक्षायां लिंगात् अर्थज्ञाने विनियोगः इति उपाय नियम पर्यवसायी नास्ति अध्ययनम्। अतः तस्य यत्र वेदेन वेदार्थो ज्ञातव्यः इति यथा स्मार्तेऽपि भवति। वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृत वेदविदेव चाहम्। यद्वा वेदाः केषाञ्चित् मते वेदाः अक्षरराशिः न भवति। वेदेनैव वेदाध्ययनेनैव वेदार्थः ज्ञायते इति उपाय नियम पर्यवसायी तत् नास्ति स्वाध्याय विधेः। अतः तस्य नियतोपास्य अध्ययनादि अनुष्ठान उपयोगी ज्ञानात्
पवमान इष्टेर आहवनीयादि अग्निहोत्र आहवनीयवत् संभवादि व्यावृत्तौ अपि अग्निहोत्रादिपेक्ष उपयोगिनि ज्ञाने संभवतः तस्य त्यागो न युक्तः इति। अर्थज्ञानोपाय नियम प्रापकात् लिंगाद अधीत्य स्नायाद इत्यादि कृत्वा श्रुतेः प्रबलत्वात्। ज्ञानोपाय नियम प्रापकात् यदि लिंगात् अर्थज्ञानोपाय नियम प्रापक लिंगात् अधीत्य स्नायाद इति कृत्वा श्रुतेः प्राबल्यात् श्रौतत्वात् इति त्वा श्रुतेः कृत्वा स्नात्वा स्नात्वा अर्थ वर्तते स्नात्वा अस्मिन् कृत्वा प्रत्यय वर्तते। कृत्वा तो सुनः कृत्वा श्रुतिः कृत्वा श्रुतिः प्रबलतरः। स्नात्वा अधीत्य स्नायात् अधीत्य इत्यस्मिन् कृत्वा श्रुतिः तत्र लेप् अधीत्य स्नायात् इत्यत्र कृत्वाः श्रुतेः प्रबलत्वात् न च स्मृतिगतत्वा श्रुतितः श्रुति तदर्थगतं लिंगं प्रारभ्यते। यदि स्मृतिषु कृत्वा प्रत्ययः भवति तस्मात् श्रौतपक्षे या कृत्वा श्रुतिः भवति सा श्रुतिः प्रबलतरा मन्यते। अर्थात अधीत्य स्नायात्। तो अधीत्य इति पदेन श्रौतपक्षे केवलम् अक्षरग्रहणमात्रम् एव भवति। अधीत्य इति अक्षरग्रहणमेव भवति। अक्षरग्रहणम् एव भवति। इतः अग्रे पश्चात् भविष्यति। ओम नमो अहमर्थाय लोकानां सिद्धिहेतवे सच्चिदानंद रूपाय शिवाय परमात्मने नारायण। प्रणमामि नमो नारायण प्रणमामि। எத்தனை பக்கம் 52 52 + 12 எவ்வளோ?